कार्यं किम्? पूर्वपठितानां शब्दानां धातुरूपाणां च पुनरावर्तनं, श्लोकानां अभ्यासः, पुनश्च पठनाभ्यासं च कुर्मः। तर्हि प्रश्नानाम् अवकाशः। प्रथमम् अत्र आगतान् प्रश्नान् पठामि। दृष्ट्वा इत्यस्य विलोक्य इत्यपि भवति। मिथः इति किं क्रियापदं न, तिङन्तं न, सुबन्तः। मिथः रहस्यं, गुह्यम् इत्यादि अपि पर्यायपदानि सन्ति। तत्र स्लैड् मध्ये परिवर्तयिष्यामि। कृष्णमूर्तिमहोदयेन वाक्ये योजयत इत्यत्र वाक्यानि लिखितानि। दृष्ट्वा इत्यस्य, अहं चलच्चित्रं दृष्ट्वा गृहम् आगच्छामि। सम्यक्। यदा तदा, यदा इच्छसि तदा गृहम् आगच्छति। अस्तु, कदाचित् माता पुत्रं वा पुत्रीं च पुत्रीं वा एवं कथयेत्। उक्त्वा, एवम् उक्त्वा वेतालः पुनः वृक्षम् आरूढवान्। सम्यक्। अवदन्, छात्राः पाठशाला शालायाम् उच्चैः अवदन्। शालायाम् इन् द स्कूल् इति खलु, सप्तमी विभक्तिः। मन्ये, अहं मन्ये अस्मि इति वदति पण्डितः। अस्तु, अहं मन्ये इति पण्डितः वदति, एवं भवतु वाक्यम्। अहं मन्ये इति पण्डितः वदति। वाग्मी इत्यत्र गकारद्वयं, तत्र केचन नियमाः सन्ति, अतः गकारद्वयं भवति। वाट् डस् अमर मीन्? अमरकोशः इति यत्र शब्दानां पर्यायपदानि सन्ति, सः अमरकोशः इति उच्यते। अत्र अमरः इत्येव दत्तः। काश्यपी इति दीर्घः एव, ईकारान्तः दीर्घः एव, स्त्रीलिङ्गः। पर्व इत्येव, पर्वम् इति न भवति। आम्, पूजाम् इत्यत्र सम्यक् करिष्यामि। वाट् इस् द मीनिङ्ग् आफ् खलु? इज़न्ट् इट् इति यथा पृच्छामः खलु, तथैव खलु इत्यस्य सः अर्थः। खलु, ननु इति समानार्थः। मिथः इत्यस्य अन्योन्यं, परस्परम् इत्यपि अर्थः अस्ति, परन्तु अत्र पाठे समाहूय वदन् मिथः, पाठे यथा पश्यामः तदानीं रहस्यम् इति समीचीनमिति भासते। अस्तु, तर्हि इण्टर्मीडियट् असेस्मेण्ट्। इतोपि केवलं 40 जनाः स्वीकृतवन्तः, इतोपि जनाः स्वीकुर्वन्तु इति चिन्तयामि, अनन्तरमेव वदामि वा इति चिन्तितवती। अस्तु, चिन्ता नास्ति, अधुनैव वदामि।
प्रायः सर्वेपि उत्तराणि प्राप्तवन्तः इति चिन्तयामि। यदि संशयः अस्ति चेत् तदपि ज्ञास्यामः अत्र। प्रथमः प्रश्नस्य उत्तरं चिनुत इत्यत्र डैश स्वर्गवासः सत्सङ्गः दुर्जनसङ्गः प्रियवाक्यं पुनः हानिः इति आसीत्। तत्र सत्सङ्गः तत्र लोकोक्तयः इत्यत्र सत्सङ्गः स्वर्गवासः इति उक्तिः आसीत्। सज्जनः केषु जागर्ति सज्जनः परोपकारेषु जागर्ति। तुलसी कीदृशी तुलसी चतुर्वर्गफलप्रदा औषधगुणयुक्ता सर्वरोगनिवारिणी भारतीयानां देवता। अत्र विद्यमानाः चत्वारः अपि चत्वारि अपि समीचीनानि उत्तराणि। कः कूपे अपतत् उपमन्युः इति उत्तरं। पराशरात्मजः कः व्यासः। तत्र श्लोके व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। पराशरात्मजः व्यासः। वृक्षाः कीदृशाः वृक्षाः सत्पुरुषाः। वृक्षा सत्पुरुषा इव इति सुभाषितपङ्क्तिः। छायामन्यस्य तिष्ठन् छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयम् आतपे फलान्यपि परार्थाय वृक्षात् सत्पुरुषा इव। दोषवर्जितानि कानि दुर्लभानि दोषवर्जितानि कार्याणि दुर्लभानि। व्यये कृते किं नित्यं वर्धते व्यये कृते वर्धत एव नित्यम् इति विद्या इति उत्तरम्। तत्र धनम् इत्यपि किम् आप्शन् अस्ति परन्तु विद्या धनम् इति कारणतः केवलं विद्या इति समीचीनम् उत्तरम्। अग्रे गवां क्षीरं मा स्वीकार्षीहि एतं वाक्यं कः वदति धौम्यः वदति। विश्वपावनी का विश्वपावनी तुलसी। डैश पुरुषो दासः अर्थस्य पुरुषो दासः इति लोकोक्तिः। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव डैश वचने का दरिद्रता तस्मात् तदेव वक्तव्यम् इति सुभाषिते वर्तते। डैश यदि न सिध्यति कोत्र दोषः यत्ने कृते यदि न सिध्यति कोत्र दोषः इति एतदपि सुभाषित एषा अपि सुभाषितपङ्क्तिरेव। सम्पत्तौ च विपत्तौ च महतामेकरूपता तत्र महतामेकरूपता इत्यस्यैव प्रकाराः भिन्नाः दत्ताः आप्शन्स् मध्ये अतः समीचीनं किम् इति तदेव चेतव्यम्। पर्यायपदानि लिखत वृक्षाः चत्वारि अपि समीचीनानि उत्तराणि। पादपः तरुः महीरुहः शाखी रविः आदित्यः अर्यमा भानुः त्रीणि समीचीनानि उत्तराणि। वृन्दा वैष्णवी विष्णुवल्लभा तुलसी इति समीचीनानि उत्तराणि। व्यासः अत्र चत्वारि अपि समीचीनानि उत्तराणि। बादरायणः पाराशर्यः पराशरस्य पुत्रः पाराशर्यः सत्यवतीसुतः वासिष्ठः वसिष्ठस्य पौत्रः वासिष्ठः। अग्रे योग्यविभक्तिप्रयोगं कृत्वा रिक्तस्थानानि पूरयत। डैश परितः वृक्षाः आसन् गृहमिति आवरणे अस्ति
परितः उभयतः समय निकषा इति यदा भवति तदा सर्वदापि द्वितीया विभक्तिः एव भवेत्। अतः गृहं परितः, तदनन्तरं डैश गुरवे नमः, तत्शब्दः वयं श्लोकेषु अपि बहुत्र पश्यामः, तस्मै श्री गुरवे नमः, यत्र नमः स्वस्ति स्वाहा इत्यादयः भवन्ति तदानीं चतुर्थी विभक्ति एव भवति। गुरवे नमः, हरये नमः, अत्र गुरवे इत्यत्रापि चतुर्थी विभक्तिः एव अस्ति, अतः तस्मै गुरवे नमः। पुत्री डैश साकं मन्दिरम् अगच्छत्, पितृशब्दः, साकं सह सार्धम् इति यदा भवति तदानीं तृतीया विभक्तिः भवति, अतः पित्रा साकं, पित्रा इति उत्तरम्। छात्रः डैश विना पाठं न पठति, अत्र पूर्वमेव ज्ञातवन्तः विना इति अत्र भवति तत्र द्वितीया तृतीया पञ्चमी विभक्तिः भवति इति। तर्हि तत्र अत्र अस्माकं कृते आप्शन्स् किं किम् आसीत्? पुस्तकं, पुस्तकाय, पुस्तके, पुस्तकेन इति आसीत्। तर्हि द्वितीया तृतीया विभक्तिः अत्र दृश्यते, पुस्तकं, पुस्तकेन इति, अतः तदुभयमपि समीचीनम् उत्तरम्। डैश विना परिश्रमे, डैश विना सुखं नोपलभ्यते, परिश्रम इति शब्दः अत्रापि विना इति अस्ति, अतः द्वितीया तृतीया पञ्चमी विभक्तिः अस्ति चेत् तानि समीचीनानि उत्तराणि। आप्शन्स् परिश्रमं, परिश्रमस्य, परिश्रमात्, परिश्रमः इति आसीत्, अतः परिश्रमं, परिश्रमात् इति समीचीने उत्तरे। अग्रे समीचीनेन वचनेन रिक्तस्थानं पूरयत। लक्ष्मीः इति विसर्गसहितः दीर्घः, समीचीनम् उत्तरं। लक्ष्मी इत्यपि अस्ति, लक्ष्मीः इति समीचीनम् उत्तरं। वारि, वारि वारिणी, वारीणि, तत्र वारिणी नी इत्यत्र दीर्घः अपेक्षितः, तत् समीचीनम् उत्तरम्। अमुष्यै अमूभ्याम्, अमूभ्यः इति समीचीनम् उत्तरम्। कृष्णे कृष्णयोः कृष्णेषु, कृष्णे सप्तमी विभक्तिः। शम्भोः शम्भोः शम्भूनां, षष्ठी विभक्तिः द्विवचनं, तत्र लेखने कथं लेखनीयम् इत्यत्र ज्ञानं भवेत् शम्भोः इति। अब्रवीः अब्रवीः डैश अब्रूत इति अस्ति, अब्रूतम् इति उत्तरम्। अकरवम् अकुर्व अकुर्म इति उत्तरम्, अकरवाव अकरवाम इत्यादि न। वर्तसे मध्यमपुरुषः, वर्तसे वर्तेथे वर्तध्वे, वर्तध्वे इति समीचीनम् उत्तरम्। अस्ति स्तः सन्ति, तत्र स्तः इत्यत्र तकारः अल्पप्राणः वा महाप्राणः प्राणः वा इति किं भ्रमः सञ्जाय भवेत्, अतः स्तः इति अल्पप्राणः एव। एतदपि वयं पठितवन्तः, लङ्लकारे यदा उपसर्गः योज्यते तदानीम् उपसर्गस्य अकारः न भवति, उपसर्गः अनन्तरं मेल्यते। सम् इति उपसर्गः, अभवत् इति लङ्लकारः, समभवत्, क्षम्यतां मध्यमपुरुषे अस्ति प्रश्नः, समभवः, समभवतं, समभवत, समभवः इति उत्तरम्। अग्रे सन्धिं विभज्य अथवा संयोज्य सन्धिना उत्तरं चिनुत। गुरु प्लस उपदेशः, गुरूपदेशः, गुरु इति दीर्घः भवेत्। प्रत्यागच्छत्,
संधि विभाग करणीय प्रति प्लस आगच्छत् प्रत्यागच्छत् अत्र आ इति उपसर्गः अगच्छत् इति लङ्लकार रूपम् अतः प्रत्यागच्छत् भाव प्लस ऐक्यम् भावैक्यम् सोहम् विभागः सो प्लस अहम् ग्रीष्म प्लस ऋतुः ग्रीष्मर्तुः बालकौ प्लस एतौ बालकावेतौ वृक्षाः आतपे डैश छायां यच्छन्ति अत्र त्वा प्रत्यय त्वा इति आवरणे दत्तः अस्ति तर्हि त्वा प्रत्यय रूपं किं साधु रूपं इति चित्वा चयनीयं तत्र ऑप्शन सन्ति स्थित्वा स्थातुं स्थात्वा तिष्ठित्वा इति तिष्ठति इत्यस्य यद्यपि स्था इति धातुः परन्तु यदा त्वा प्रत्ययः भवति तदानीं स्थित्वा इति रूपं भवति बालकः गृहं डैश अभ्यासं करोति लेप् लेबन्तं रूपं चयनीयम् आगत्य अगम्य गत्य अगत्य इति रूपाणि सन्ति परन्तु आगत्य इति समीचीनं रूपं लेबन्तं आ इति उपसर्गः सः अर्थं डैश पाठं पठति पुनः लेबन्तरूपं चेतव्यम् अर्थम् एकं ज्ञात्वा त्वा रूपं भवति चेत् ज्ञात्वा इति भवति अत्र ऑप्शन्स् विज्ञाय खादित्वा ज्ञत्वा कर्तुम् इति अस्ति तर्हि उत्तरं विज्ञाय इत्येव भवति देवं डैश देवालयं गच्छामि तुमुन् रूपं द्रष्टव्यम् अतः देवं वन्दितुं देवं नमस्कर्तुम् अथवा वन्दितुं वन्दितुम् इति शुद्धं रूपं छात्रः अन्तः डैश अध्यापकम् अनुमतिं प्रार्थयति प्रवेष्टुम् इति उत्तरं प्रविशति इति लट्लकाररूपं प्रवेष्टुम् इति तुमुन्नन्तं रूपं तत्र प्रविष्टुम् इत्यपि दोषः प्रविश्य इति तु त्वान्तं रूपं भवति प्रविशितुम् इत्यपि असाधुरूपम् अत्र किमर्थं केवलं प्रत्ययाः आवरणे दत्ताः न तु धातुना सह किमर्थं न दत्ताः इत्युक्ते भवन्तः किम् अर्थमपि अवगच्छन्ति वा इति परीक्षितुमेव अग्रे किं शुद्धं वा अशुद्धं वा इति चेतव्यं तत्र पद सन्धि उदाहरणानि सन्ति सन्धिः समीचीनः वा अथवा पदविभागः समीचीनः वा इत्यादि तत्र अवलोक्यते रघु प्लस उत्तमः रघु इत्यत्र उकारः अस्ति पूर्वपदस्य अन्ते उत्तरपदस्य आदौ उकारः अस्ति अतः रघूत्तमः इति सवर्णदीर्घसन्धिः भवति न तु गुणसन्धिः अतः अत्र रघु प्लस उत्तमः रघूत्तमः गुणसन्धिः इति दत्तः अतः अशुद्धम् इति उत्तरम् अनन्तरं वारिषु प्लस इह वारिष्विह वारिषु इह यथा मनु प्लस अन्तरं मन्वन्तरम् इति भवति तद्वत् अत्र वकारः आदेशः भवति यण् सन्धिः एषः अतः रूपं शुद्धमस्ति उभावपि उभौ प्लस अपि यान्तवान्तादेशसन्धिः समीचीनं शुद्धम् इति उत्तरम् परा प्लस भू प्लस ल्यप् परा भूत्वा इति अस्ति सर्वदा त्वा भवति चेत् दृष्ट्वा भूत्वा इत्यादि भवति परन्तु अत्र परा इति उपसर्गः अस्ति इति कारणतः
ल्यप्पित्यपि दत्तमस्ति, अतः पराभूय इति समीचीनम् उत्तरम्, अतः एतत् अशुद्धम् इति उत्तरं चेतव्यम्। लिख प्लस तुमुन्, लेखितुम् इति समीचीनं रूपम्, अत्र लिखितुम् इति दत्तमस्ति प्रश्ने, अतः अशुद्धम् इति समीचीनम् उत्तरम् अत्र। अन्तिमं नी प्लस त्वा, नी त्वा इति समीचीनम् उत्तरं, शुद्धम् इति उत्तरं चेतव्यम्। प्रायः ज्ञातवन्तः इति मन्ये। वृक्षाः अस्तु, पश्यामि एकवारम्। अस्तु, हा, वृक्षः इति प्रश्नः भवितव्यः आसीत्। वृक्षाः इति चेत् पादपाः, महीरुहाः, तरवः इति भवति तदा। शाखयः इति एवं भवन्ति। अभितः परितः समय, अभितः उभयतः परितः समया निकषा, हा प्रतियोगेषु इति किञ्चित् सूत्रमस्ति। तत्र निकषा इति यदा भवति, निकषा इति पर्टिक्युलर् वर्ड्, यदा निकषा इति एतदेव पदं भवति तदानीं द्वितीया विभक्तिः भवति। परन्तु निकषा इत्यस्य अर्थः समीपम् इत्यपि अर्थः अस्ति, परन्तु समीपे इति यदा भवति तदानीं सप्तमी विभक्तिः भवति। तस्य समीपे अस्ति अथवा तस्य समीपे इत्यस्य अपेक्षया तस्मिन् अस्ति एवमपि शक्यते। समन्ततः कुत्र भगिनि? अस्तु, यदि अन्येषां प्रश्नाः सन्ति चेत्। चन्द्ररेखा भगिनि, समन्ततः मैडम्, समन्ततः परितः अभितः द्वितीया विभक्ति, आम् उभयतः इत्यत्रापि द्वितीया एव। समन्ततः मीन्स् आल्सो आल् अराउण्ड्, आम् शक्यते। परन्तु तत्र सूत्रे कथम् अस्ति इत्युक्ते यदा ते एव, तानि एव पदानि भवन्ति तदा द्वितीया विभक्तिः भवति इति नियमः। समन्ततः अभितः परितः, दीस् त्री वर्ड्स् टेक् द्वितीया विभक्ति, बट् पार्श्वे समीपे दे टेक् द्वितीया, दे टेक् षष्ठी विभक्ति। मम पार्श्वे खड्गः आसीत्, दट् वानर स्टोरी, दट् वानर स्टोरी, तस्य पार्श्वे खड्गम् आसीत्, वानरस्य पार्श्वे, वानरस्य समीपे, और सत्यं रेपस्य समीपे, सो वी टेक् सिक्स विभक्ति, आम् षष्ठी विभक्ति। But I don't know about Nikasha, I don't know. You're saying second Vibhakti. Nikasha, please clarify. एकक्षणं भगिनि, ऐ हेव् त्री एक्साम्स् आन् दिस् सण्डे, सो प्लीज़् क्लेरिफै दिस्।
आम आम दर्शयामि एकक्षणम्। अत्र दृश्यते वा मम स्क्रीन्? आम् अत्र कर्मणि द्वितीया इति किञ्चित् सूत्रम् अस्ति। तत्र अभितः परितः समया निकषा हा प्रतियोगेति इति। सो निकषा विल बी सेकंड विभक्ति एंड समीपे अभिते पार्श्वे इज सिक्स्थ विभक्ति। आम् सत्यम्। अत्र द्रष्टुं शक्नुवन्ति अभितः परितः समया निकषा हा प्रतियोगेषु च दृश्यते अभितो ग्रामम्। Okay. And they have missed samantatah, but it is also vitya vibhakti. Samantatah. Thank you. Dhanyavad. Dhanyavad. Raja Raman Mahodaya. Ram Ram Ram. Ram Ram Ram. This Dasa Guna, can you explain? I thought it is 10 times. You are telling 10% extra, 110. In this Udyoga Labhate Dhanam. Dasha Gunitam. Dasha Gunitam. Idanim Saha, Ekaram Saha, Shetra Khanana Mityadikam Kritva, Dasha Sahasram Arjayati. Evam परंतु सह न जानाति पित्रा किम् उक्त पितुराशयं सह न जानाति। यदा ते खननादिकं कर्षणादिकं च कृत्वा धान्यं प्राप्तवन्तः पूर्वं यावद् अर्जयन्ति स्म तस्य दशगुणितं सर्वेपि सर्वेषामपि परिश्रमः तत्र अस्ति खलु अतः दशगुणितं धान्यं तैः प्राप्तम् इति तथा। नो दट कथा अंडरस्टूड But dasa gunitam, how it becomes 110%? That can you explain? Dasa guna is what? 110% or 10 times? 110% eva. Eva, acha. But gunam is what? Percent? गुणम तत्र गुणनम इति यत् मल्टीपल इति कुर्मः मल्टीप्लाई तथा गुणनम इति एतद् विषये अहम् अग्रिम कक्षायां कथयामि। धन्यवादः धन्यवादः। अग्रे सीतारामन् महोदय। चतुर्दश पाठस्य अभ्यासे फोर्थ क्वेश्चन संधिं विभज्य नाम लिखता तत्र फोर्थ क्वेश्चन कुत्रापि संधि हुआ फोर्थ क्वेश्चन कुत्रापि तत्र पुस्तके अवग्रह चिन्ह दत्तवत्तः अवगचनम् अस्ति अवग्रह चिन्हः नापेक्षितः कुत्रापि इति सवर्ण दीर्घ सन्धिः एव अवग्रह चिन्हः नो नो प्लेस इन देयर नथिंग न मास्टर धन्यवादः अस्तु धन्यवादः महोदय। अग्रे हरिन मेहता महोदय। आम भगिनी कुड यू गो टू स्लाइड 23 So here, the second last sentence, Krutva Dashagunam Dhanyam Prapnuvan, shouldn't that be Prapnuvantaha? Praptavantaha iti shakyate. Praptavantaha, okay. So they are the same, right? Praptavantaha? Aamam, sammyakeva. Okay. Tatra tavatu pratyaha upayuktaha, atra lakaraha upayuktaha, tavaneva vetyata. Oh, okay, got it, okay. And could you go to slide 29? So here, Shruyatam, shouldn't it be Bahuvachana? No. Shruyatam is Lot Lakara Prathama Purusha. And that is a Ekvachana, is it? Okay. Tatra Puram Drishyate Iti
किञ्चित् क्रियापदम् अस्माभिः पठितं, स्मरन्ति वा? तत्र कर्मणि प्रयोगः केवलं प्रायः लट्लकाररूपमेव पठितवन्तः इति चिन्तयामि, परन्तु कर्मणि लोट्लकारः दृश्यताम् इति भवति, तद्वदेव अत्र श्रूयताम् इति भवति. ओके ओके, धन्यवादः. दर्शयिष्यामि. दृश्यते वा? आम् आं भगिनि. अत्र दृश्यते इति लट्लकाररूपं, दृश्यतां भावकर्मणोः लोट्लकारः, दृश्यतां दृश्येतां दृश्यन्तां, दृश्यस्य दृश्येतां दृश्यत्वम्, एवं रूपाणि भवन्ति. ओके, थैंक यू. या, धन्यवादः. धन्यवादः. प्रायः अन्तिमप्रश्नः इदानीं. Yes, madam, I want to answer about that person who said tenfold jump. Tenfold, how it increased tenfold. Can I answer or can I say? The name of this lesson is Mehnat Ka Phal, Udyogat Labhte Dhanam. So when these four sons, they dug up the entire field and they also plowed the field. So the yield jumped 10 times. They like even in companies also, mehnat ka phal, when the profit increases 10 times, that is what they want to say, ki har saal itna nahi hota tha ann, lekin is varsh dash guna ann prapt hua. That is what I understood. Because every the father used to do the work and he was not getting so much. But when these four sons dug up the entire field, plowed it, the fertility improved, and so they got 10 times what they were getting earlier. Samyak. Evam ayameva ashayaha tatra uktaha. So because the heading also is saying Udyogat Labhate Dhanam. Mehnat ka phal mila. Mehnat se dhan prapt hua. Thank you. Dhanyavadah. Okay. Thank you. Astu. Tarhi samayaha jataha. Punaha. मेलिष्यामः अग्रिमकक्षायां. धन्यवादः. एवमेव सर्वेपि कक्षायां भागं गृह्णन्तु. पठनं यदा यदा पठनं भवति तदानीं पठामः. अद्य सर्वेपि बहवः अद्य अहमपि बहूनि नूतनानि नामानि अत्र दृष्टवती. तेपि पठितवन्तः इति हर्षः. अस्तु, मिलामः. धन्यवादाः.